नमस्ते प्रिय प्रेक्षकाः। अत श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः सप्तमः श्लोकः अहमत्र पठामि। जिदात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानावमानयोः। अथ श्लोकस्य पदच्छेदः। जिदात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानावमानयोः। अनन्तरम् अन्वयः। जिदात्मनः प्रशान्तस्य शीतोष्णसुखदुःखेषु तथा मानावमानयोः परमात्मा सहितः वर्तते। अन्ते सारांशश्च। देहेन्द्रियादिसङ्घातं विजितः स्वात्मनः वशीकृत्य शान्तिम् अनुभवतः योगिनः ब्रह्मस्वरूपं शीतोष्णसुखदुःखेषु मानावमानेषु च समभावनया वर्तिष्यमाणः अन्तरात्मा एव वर्तते इति श्लोकस्य सारांशः। धन्यवादः।